नमामि देवं परमव्ययम् उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारणं नमामि रोगापहरणं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोत्थबीजरूपं नमामि विश्वस्थितिकारणं नमामि संहारकरं नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममे अभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि नमामि दातारं दीप्सितान नमामि सोमेशमुमेशमाद नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यातितं नमामि तं पापहरं नमामि नमामि विश्वस्य